नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 39 श्लोकः अहमत्र पठामि। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् अकृष्णविदो मन्दान् कृष्णविद्नः विचालयेत्। अथ श्लोकस्य पदच्छेदः। प्रकृतेः गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् अकृष्णविदः मन्दान् कृष्णवित् न विचालयेत्। अनन्तरमस्य अन्वयः। प्रकृतेः गुणसम्मूढाः गुणकर्मसु सज्जन्ते अकृष्णविदः तान् मन्दान् कृष्णविद् न विचालयेत्। अन्ते श्लोकस्य सारांशश्च। प्रकृतेः गुणान् अजानन्तः मूढाः गुणानुसृतकर्मसु आसक्ताः भवन्ति। आत्मज्ञानी नरस्य तान् अल्पज्ञान् चञ्चलहृदयान् न कारयेत्। धन्यवादः।